सत्यं वद सत्यं वद रे मधु मधुरमित्तरं च सत्यं वद रे सत्यं वद रे मधु मधुरमित्तरं च सत्यं वद रे सत्यं वचन भाषणे साधु प्राज्ञमित्रत्वं प्राणुयां सर्वदा ज्येष्ठानाम् आशीषम् अभयप्रदं सिद्धिकरं सत्यं वद रे सुखजनकं शान्तिप्रदं सत्यं वद रे सत्यं वद रे मधु मधुरमित्तरं च सत्यं वद रे पूजनाम् आदर्शो जीवनं गुरुजन महापुरुषाणां द्योतकं चिन्तनम् उपनिषदपि बोधयति सत्यं वद रे प्रवृत्तिकरं दोषप्रदं सत्यं वद रे सत्यं वद रे मधु मधुरमित्तरं च सत्यं वद रे संगे वा एकोऽपि मातर् च सत्यं विपतो च विवादे च मा विस्मरत्यम् यशस्करं विजयप्रदं सत्यं वद रे शुभप्रियं मङ्गलं हि सत्यं वद रे सत्यं वद रे मधु मधुरमित्तरं च सत्यं वद रे सत्यं वद रे मधु मधुरमित्तरं च सत्यं वद रे सत्यमेव जयते।